लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरी दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनी सत्सिजां वन्दे मुकुन्दप्रियां। శ్రీ పద్మావతి అమ్మవారి కళ్యాణోత్సవానికి వచ్చినటువంటి భక్తులకు మరియు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్త జన సముద్రమునకు శ్రీ పద్మావతి అమ్మవారి ఆశీస్సులు. శ్రీ పద్మావతి అమ్మవారి కళ్యాణోత్సవం జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా అర్చకులు చేసేటువంటి విధి విధానాలను పరిశీలిస్తూ తదేక దృష్టితో అమ్మవారిని స్వామివారిని ప్రార్థించండి. మేము సంకల్పం చెప్తాము. మేము సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోనే సంకల్పం చెప్పుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోని స్మరించుకుంటూ స్వామివారిని అమ్మవారిని ప్రార్థించి స్వామివారి అమ్మవారి యొక్క అనుగ్రహానికి పాత్రులు కండి. శ్రీ పద్మావతీ దేవ్యై నమః. శుక్లాం వరదరం విష్ణుం ద్విజవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యశద్వరదవక్తాక్షపారిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షీరం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తి శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ భాదే జంబోద్వీపే భరతవర్షే భర్తఖండే మేరోః అశ్విన్నమర్తమానే వ్యవహారకే చంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీ విశ్వావసో నామ సంవత్సరే ఉత్తరాయణే గ్రీష్మఋతు ఆషాఢమాసే శుక్లపక్షే షష్ఠ్యాయాం వాసరః వాసరస్తు బ్రహ్మవాసరస్తాయాం శుభనక్షత్ర పుబ్బానక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విజేజన విశిష్టాయాం అస్యాం శుభతిథో శ్రీ భగవతాజ్ఞాయ భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగ శ్రీనివాస సమేత శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రేరవేదవిజాయిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్విలబల పురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛతాబలపున్నబలసిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూలసిద్ధ్యర్థం శ్రీ పద్మావతి పరిపూర్ణకటాక్షసిద్ధ్యర్థం శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగ
आचार्यमुखेन कारयिष्ये। श्री गुरुभ्यो नमः। श्री श्रीवत्सांकितम हृदि भावयामि। भक्तगणों, भागवत प्रियो, श्रोताओं एवं दर्शकों, आद्य आषाढ़ के षष्ठी तिथि पर शुक्ल पक्ष में भक्तजनों तिरुमल तिरुपति देवस्थान द्वारा संचालित श्री पद्मावती देवी मंदिर के सन्निधि में श्री पद्मावती देवी एवं श्री वेंकटेश्वर भगवान की कल्याणोत्सव के दर्शन पाने का सौभाग्य हमें श्री वेंकटेश्वरा भक्ति चैनल हिंदी प्रसारण द्वारा प्राप्त हो रहा है। भक्तगणों, इंदिरे हेमवर्णाभे त्वां वंदे परमात्मिकां भवसागरमग्नं मां रक्ष रक्ष महेश्वरी। भगवती पद्मावती देवी जो है यहाँ पर नूतन वधू के रूप में यहाँ पर आसीन है तथा भगवान श्री वेंकटेश्वर स्वामी जो श्री वैकुंठ के निवासी हैं, जो साक्षात परब्रह्म स्वरूपी हैं, सच्चिदानंद मूर्ति हैं, वह प्रभु यहाँ पर नित्य कल्याण चक्रवर्ती के रूप में नूतन वर के रूप में यहाँ पर आकर विराजमान है। भक्तगणों, इन नूतन वधू वरों के कल्याणोत्सव के दर्शन मात्र से ही कलिकल्मष दोषों का निवारण हो जाता है तथा अष्टविध भक्ति जिसे कहते हैं, श्रवणम कीर्तनम स्मरणम पादसेवनम अर्चनम वंदनम दास्यम सख्यम, इन आठों भक्ति मार्गों में हमें परिपूर्ति मिल जाती है तथा भगवत कैंकर्य रूपी सेवा में मग्न रहने वाले हर एक भक्त को भवसागर मग्नम माम रक्ष रक्ष महेश्वरी जैसे कह रहे हैं। भगवत सेवा में लीन, भगवत सेवा कैंकर्य करने में मग्न रहने वाले भक्तों को इस संसार सागर से, भव सागर से मुक्ति मिल जाती है, मोक्ष मिल जाता है तथा भगवत आराधना स्वरूप आदौ श्री वैष्णव संप्रदाय के अनुसार श्री विश्वक्सेन भगवान जो साक्षात श्रीमन नारायण के सेनाधिपति हैं, उनका पूजन हो रहा है। उनके पूजन के पश्चात वरुण भगवान को कलश में आवाहन कर उनका षोडशोपचार विधि से पूजन होगा। तत्पश्चात भगवान श्री आदिशेष, अनंत और शेषनाग का आवाहन करके सूत्रों में उनका पूजन होगा। लोक रक्षणा का संकल्प लेते हुए उनके भगवान एवं भगवती के हस्तों में, उनके कलाइयों में बांधा जाएगा। कैंकर्य स्वरूप ब्रह्मसूत्र जिसे कहते हैं, यज्ञोपवीत जिसे कहते हैं, यज्ञोपवीत पूजन होगा जिसमें प्रणवादि देवताओं का आवाहन कर पूजन होगा। षोडशोपचार विधियों के पश्चात नूतन वधूवरों को नित्य कल्याण चक्रवर्ती जो अखिलांड कोटि ब्रह्मांड नायक है, आश्रित वर परिपालक है, अर्चावतार स्वरूप है, उनका पूजन होगा। आइए देखकर सौभाग्य पाते हैं। पुनन्तु मनवो धिया पुनन्तु विश्वायवः जातवेद पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतो कुम्रणो यत्ते पवित्रमर्चसि अग्ने विदधमन्तरा ब्रह्म तेन पुनीमहे भाभ्यां देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्वे स्तनवो वेदपृष्टाः प्रजामदन्दस्वधमाद्येषो यज्ञस्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो पादप्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः ततावरी यज्ञे मा पुनीताम् बृहद्भिस्तविदस्त्रिभिः परिशिष्ठैर्देववन्नभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे य
यः पावमानीरध्येति ऋभिः सम्भृतकं रसं सर्वगं सपोतमश्नाति सुदिदं मातरिश्वना पावमानीर्या अध्येति ऋभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सविर्मधोदकम् पावमानी स्वस्ययनीः सुदुर्गाहि वयस्वतीः ऋषभिः सम्भृतो रसः ब्राह्मणे सुमृदगमहितं पावमानीर्दिशन्तु नः इमं लोकमथमं कामान् समर्थयन्तु नः देवी देवैः समाभृताः पावमानी स्वस्ययनीः सुदुर्गाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणे सुमृदगमहितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सतोद्यामगं हिरण्मयं येन ब्रह्मविदो वयम् ओदं ब्रह्म पुनेमहे इन्द्रस्वनीति सह मा पुनातो सोमस्वस्या वरुणः समीक्ष्या यमो राजा ब्रह्मणाभिः पुनातु मा यादवेदामोर्जयन्त्या पुनातो भोर्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नास्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। यत्र वै मृत्युः जायते यत्र यत्रेति यत्र यत्र एव मृत्युः जायते ततः एव येनम् अवेति यजते तस्मात् अग्निचिदित्यग्निचित् सर्वम् आयुः येति सर्वे हि अस्य मृत्यवः अवेष्टा इत्यवष्टाः तस्मात् अग्निचिदित्यग्निचित् न अभिचरितवा इत्यभिचरितवै प्रत्यगयेनम् अभिचार इत्यभिचारः कृणुते सूयते वै एषः यः अग्निं कृणुते देवसुभामिति देवसुभाम् एतानि हविगुंसि भवन्ति एतावन्तः वै देवानां सवाः ते एवास्मै सवान् प्रेति यच्छन्ति ते येनं सुवन्ते सवः अग्निः वर्णसव इति वर्णसवः राजसूयमिति राजसूयम् ब्रह्मसव इति ब्रह्मसवः चित्याः देवस्य त्वा सविदुः प्रसव इति प्रसवे इति आह सवितृप्रसूत इति सवितृप्रसूतः एव येनं ब्रह्मणा देवताभिः अभीति सञ्चति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अभीति सञ्चति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्या इत्यवरुद्धिः पुरस्तात् प्रत्यञ्चम् अभीति सञ्चति पुरस्तात् हि प्रतीचीनम् अन्नम् अद्यते शीर्षतः अभीति सिञ्चति शीर्षतः हि अन्नम् अद्यते येति मुखात् अन्ववस्रावयतीत्यनु अवस्रावयति मुखतः एव अस्मै अन्नाद्यमित्यन्ना अद्यं दधाति अग्नेः त्वा साम्राज्येनेति राज्येनाभीति सञ्चामीति आह एषः वै अग्नेः सवः तेन एव येनम् अभीति सञ्चति बृहस्पतेः त्वा साम्राज्येनेति राज्येनाभीति सञ्चामीति आह ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव येनम् अभीति सञ्चति इन्द्रस्य त्वा साम्राज्येनेति राज्येनाभीति सञ्चामीति आह
इन्द्रियं एवास्मिन्नेव उपरिष्टात् दधाति एतत् वै राजसो यस्येति राजा सूयस्य रूपं यः एवं विद्वान् अग्निं चिनुते उभौ एव लोकौ अभीति जयति यः च राजसो येनेति राजा सूयेन ईजानस्य यः च अग्निचिदैत्यग्निचिदः इन्द्रस्य सुषुवाणस्य दशधेति दशाधा इन्द्रियं वीर्यं परेति अपदत् तद् देवाः सौत्रामन्यासमिति अभरन् सूयते वै एषः यः अग्निं चिनुते अग्निं छित्त्वा सौत्रामन्या यजेत इन्द्रियम् एव वीर्यं संभृत्येति संभृत्य आत्मन् धत्ते सजोरिति साजोः अब्दः अयावभिरित्ययावाभिः सजोरिति साजोः उषाः अरुणिभिः सजोरिति साजोः सूर्यः एतसेना सजोषाविति साजोषौ अश्विना दगंसोभिरितिदगंसाभिः सजोरिति साजोः अग्निः वैश्वानरः इडाभिः घृतेन स्वाहा संवत्सर इति संवत्सरः वै अब्दः मासाः यावाः उषाः अरुणी सूर्यः एतसा इमे इति अश्विना संवत्सर इति संवत्सरः अग्निः वैश्वानरः पशवः इडा पशवः घृतं संवत्सरमिति संवत्सरम् पशवः अनुप्रेति जायन्ते संवत्सरेणेति संवत्सरेण एव अस्मै पशून् प्रेति जनयति दर्भस्तम्भ इति दर्भ स्तम्भे जुहोति यत् वै अस्याः अमृतं यत् वीर्यं तत् दर्भाः तस्मिन् जुहोति प्रेति एव जायते अन्नाद इत्यन्नादः भवति यस्य एवं जुह्वति एताः वै देवताः अग्नेः पुरस्तात् भागा इति पुरस्तात् भागाः ताः एव प्रीणाति अथो इति चक्षुः एव अग्नेः पुरस्तात् प्रतीति दधाति अनन्धः भवति यः एवं वेद आपः वै इदम् अग्रे सलिलम् आसीत् सः प्रजापतिरिति प्रजापतिः पुष्करपर्ण इति पुष्करपर्णे वातः भूतः अलेलायत् सः प्रतिष्ठामिति प्रतिष्ठां न अविन्दता सः एतद् अपां कुलायम् अपश्यत् तस्मिन् अग्निम् अचिनुत तद् यम् अभवत् ततः वै सः प्रतीति अधिष्ठत् यां पुरस्ताद् उपादधादित्युपादधात् तत् शिरः अभवत् सा प्राचीदिक् यां दक्षिणतः उपादधादित्युपादधात् सः दक्षिणः पक्षः अभवत् यां पश्चात् उपादधादित्युपादधात् तत् पुच्छम् अभवत् सा प्रतीचीदिक् यां पश्चात् उपादधात् सः दक्षिणः पक्षः अभवत् सा दक्षिणादिक् यां पश्चात् उपादधादित्युपादधात् तत् पुच्छम् अभवत् सा प्रतीचीदिक् याम् उत्तरतः उपादधादित्युपादधात् सः उत्तर इत्युत्तरः पक्षः अभवत् सा उदीचीदिक् याम् उपरिष्टात् उपादधादित्युपादधात् तत् पृष्ठम् अभवत् सा ऊर्ध्वादिक् इयं वै अग्निः पञ्चेष्टक इति पञ्च इष्टकः तस्मात् यद् अस्यां खनन्ति अभीति इष्टकां कृन्दन्ति अभीति शर्करा सर्वा वै इयं वयोभ्यैति वयः नक्तं दृशे दीप्यते तस्मात् इमां वयागुंसि नक्तं न अधीति आसुते यः एवं विद्वान् अग्निं चिनुते प्रतीति एव तिष्ठति अभीति दिशः जयति आग्नेयः वै ब्राह्मणः तस्मात् ब्राह्मणः सर्वासु दिक्षु अर्धुकं स्वाम् एव तत् दिशम् अन्विति इति अपां वै अग्निः कुलायं तस्मात् आपः अग्निं हारुकाः स्वाम् एव तत् योनिं प्रेति विशन्ति संवत्सरमिति संवत्सरम् मुख्यं भृत्वा द्वितीये संवत्सर इति संवत्सरे आग्नेयम् अष्टाकपालमित्यष्टाकपालम्
निरतिवपेते ऐन्द्रम् एकादशकपालमित्येकादशाकपालम् वैश्वदेवमिति वैश्वादेवम् द्वादशकपालमिति द्वादशाकपालम् वारस्वत्यं चरुम् वैष्णवं त्रिकपालमिति द्विकपालम् तिये संवत्सर इति संवत्सरे अभिजितेत्यभिजिता यजेता यत् अष्टाकपाल इत्यष्टाकपालः भवति अष्टाक्षरेत्यष्टाक्षर गायत्री आग्नेयं गायत्रं प्रातः सवनमिति प्रातः सवनमिति प्रातः सवनम् एव तेन दाधारा गायत्रीं छन्दः यद् एकादशकपाल इत्येकादशकपालः भवति एकादशाक्षरेत्येकादशाक्षरा ऋटुक ऐन्द्रं त्रैष्टभं माध्यन्दिनं सवनं माध्यन्दिनम् एव सवनं तेन दाधार त्रिष्टभं छन्दः यत् द्वादशकपाल इति द्वादशकपालः भवति द्वादशाक्षरेति द्वादश अक्षरा जगति वैश्वदेवमिति वैश्वादेवं जागतं तृतीयसवनमिति तृतीयसवनं तृतीयसवनमिति तृतीयसवनम् एव तेन दाधारा जगतीं छन्दः यत् भारस्वत्याः चरो भवति ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मा एव तेन दाधारा यत् वैष्णवः त्रिकपाल इति त्रिकपालः भवति यज्ञः वै विष्णुः यज्ञम् एव तेन दाधारा यत् तृतीये संवत्सर इति संवत्सरे अभिजितेत्यभिजिता यजते अभिजित्या इत्यभिजित्यते संवत्सरमिति अक्षरं मुख्यं विभक्ति इमम् एव तेन लोकं शृणोति यत् द्वितीये संवत्सर इति संवत्सरे अग्निं चिनुते अन्तरिक्षं एव तेन शृणोति यत् तृतीये संवत्सर इति संवत्सरे यजते अमुम् एव तेन लोकं शृणोति एतं वै परः आत्मानः कक्षीवानिति कक्षीवान् औषधः वीतहव्य इति वीतहव्यः श्रायसः दशदस्यो पौरुगुत्स्य इति पौरुगुत्स्यः प्रजाकामा इति प्रजाकामाः अचिन्वता ततः वै ते सहस्रकं सहस्रमिति सहस्रं सहस्रं पुत्रान् अविन्दन्ता प्रथते प्रजयेति प्राजया पशुभिरिति पशुभितां मात्राम् आप्नोति यां ते अगच्छन् यः एवं विद्वान् एतम् अग्निं चिनुते प्रजापतिरिति प्रजापतिः अग्निम् अचिनुता सः क्षुरवभिरिति क्षुरवभिः भूत्वा अतिष्ठति तं देवाः बिभ्यतः न उपेति आयन् ते छन्दोभिरिति छन्दः भि आत्मानं छादयित्वा उपेति आयन् तत् छन्दसां छन्दस्त्वमिति छन्दः त्वं ब्रह्मा वै छन्दागंसि ब्रह्मणः एतत् रूपं यत् कृष्णाजिनमिति कृष्ण अजिनं कार्ष्णि इति उपानः उपेति मुञ्चते छन्दोभिरिति छन्दः भि एव आत्मानं छादयित्वा अग्निम् उपेति चरति आत्मनः अहिंसायै देवनिधिरिति देवनिधिः वै एषः निति धीयते यत् अग्निः अन्ये वा वै निधिमिति निधिम् अगुप्तं विन्दन्ति न प्रतिप्रेति जानाति उघां येति क्रामति आत्मानं येव अधिपामित्यधिपाम् कुरुते गुप्ते अथो इति खलु आहो न आक्रम्येत्या आक्रम्या इति नैरृतीति नैहेरति उखायत् आक्रामेदित्या आक्रामेत् निरृत्या इति निहृत्य आत्मानम् अवीति दध्यात् तस्मात् न आक्रम्येत्या आक्रम्या पुरुषशीर्षमिति पुरुष शीर्षम् उपेति दधाति गुप्ते अथो इति यथा ब्रूयात् एतत् मे गोपाय इति तादृक् एव तत् प्रजापतिरिति प्रजापतिः वै अथर्वा अग्निः एव दध्यङ् अथर्वणः तस्य इष्टकाः अस्सानि एतं हा वाव तत् ऋषिः अभ्यनुवाचेत्यभि
अनुवाच इन्द्रः तदितः अस्सभिरित्यस्माभिः इति यत् इष्टकाभिः अग्निं चिनोति सात्मानमिति सा आत्मानम् एव अग्निं चिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद शरीरं वै एतद् अग्नेः यत् चित्यः आत्मा वैश्वानरः यत् चिते वैश्वानरं जुहोति शरीरम् एव संस्कृत्या अभ्यारोहतीत्यभि आरोहति शरीरं वै एतद् यजमानः समिति कुरुते यत् अग्निं चिनुते यत् चिते वैश्वानरं जुहोति शरीरम् एव संस्कृत्या आत्मना अभ्यारोहतीत्यभि आरोहति तस्मात् तस्या न अवेतिध्यन्ति जीवन् एव देवान् अपीति येति वैश्वानर्या ऋचा पुरीशम् उपेति दधाति यं वै अग्निः वैश्वानरः तस्या एषा चितिः यत् पुरीशम् अग्निम् एव वैश्वानरं चिनुते एषा वै अग्नेः प्रिया तनोः यत् वैश्वानरः प्रियाम् एव अस्य तनुवम् अवेति रुन्धे कृष्णस्य करेष्ठोऽग्नय अत्वाजुष्ठं प्रोक्षामि वेदपरगजत्वाजुष्ठां प्रोक्षामि बर्हिराजश्रव्यस्त्वाजुष्ठं प्रोक्षामि अदित्यैर्गन्धारमदविष्टास्तपोषि ऊर्णं मदसन्दास्तृणामिद्वादस्थां देवेभ्यः भूपातय स्वाहा भुवानपतय स्वाहा भूतानां पताय स्वाहा गन्धर्वस्वाहा विश्वावसुपरे दधात विश्वचारित्यै यजामानस्य परजरजग्धर्लये ऋतः इन्द्रस्य बाहुराज दक्षिणा विश्वचारित्यै यजामानस्य परजरजग्धर्लये ऋतः मित्रावरुणोत्तोत्तरतः परे धत्तां ध्रुवेण धर्माणा विश्वचारित्यै यजामानस्य परजरजग्धर्लये ऋतः एतिहोत्रं दागवेद्युमन्तग्धसमे धीमहि अग्ने भृगन्धमन्धर समिदादसूर्यत्वा परत्वा अत्वातकस्यास्ति तपितत्ते तपितुर्बाहोस्थाः ऊर्णं दसन्दास्तृणामि स्वास्थं देवेभ्यः आत्वावसवो रुद्रादित्याः सदन्तो घृताच्चाशुजगोरुणामदेदं प्रियेण दाम्ना अप्रिय तदादितेदा घृताच्च स्वप्रन्नामदेदं प्रियेण दाम्ना अप्रिय तदादितेदा घृताच्चाशुध्रुवानामदेदं प्रियेण दाम्ना अप्रिय तदादितेद प्रियेण दाम्ना अप्रिय तदादितेदा ध्रुवा आसदन्ततश्चयो नोता विष्णो पाहि पाहि यज्ञं पाहि यज्ञपातिं पाहि मा यज्ञन्यम् वाजजद्वाजन्तादरिष्यन्तं वाजजदग्धं माज्मे नमो देवेभ्यः सदा पितृभ्यः स्वयमेव भोजास्तम् अस्कन्नमद्याज्यं देवेभ्यः सम्भृजासम् अङ्ग्रेणाविष्टोमात्तावक्रमिषं वसोमते मग्नेदच्छायामपत्तेषं विष्णोस्थानामते इतयन्द्रो वीर्यामकणोदोद्योध्वरास्तात् अग्नेवेरहोत्रं वेद्योत्यम् अवतान्त्वाद्यावा पृथिवी अवत्तं द्यावा पृथिवी तिष्ठकद्यवेभ्यन्द्राज्येन विषा भूत्स्वाहा संज्योतिषाज्योतिः अत्रापितरो मादयध्वं यथा भागमावृषायुध्वम् अमे मदन्तपितरो यथा भागमावृषायुषत उपाहुता पृथिवी मातोपमां पृथिवी माता क्वायताम् अग्निराग्नेध्रात् स्वाहा उपाहुतो ज्योष्पितोपमां ज्योष्पिता क्वायताम् अग्निराग्नेध्रात् स्वाहा मयि इन्द्रायन्द्रियं दधात् तस्मान् राजो मघवानश्चन्ताम् अस्माकग्रसन्द्वाजसत्यानश्चन्द्वाजटाः अग्नेवाजद्वाजन्द्वाजसुर्वाग्संवाजयदग्रसम्मार्ज्मे देवाजवितरे तं भावणदे बृहस्पतिं ब्रह्माणं तदाहं मनादे प्रभ्रावेमे
मनो गायत्रे गायत्रे त्रट्टभे त्रट्टजगत्ते जगत्तनट्टभे अनष्ट प्रजापतये प्रजापतरविश्वेभ्यो देवेभ्यः बृहस्पतिर्देवानां ब्रह्माहं मानुष्याणां भूर्भुवः स्वर्णिरस्तपाप्मेदमहं बृहस्पते सदा ददामि मित्रस्य त्वा चक्षुषा प्रतीक्षे देवस्य तवेतो प्रदवेश्चरार्बाहुभ्यां भोष्टास्ताभ्यां हृदयगण्णां पृथिव्यास्तानाभो साधयामि नित्या उपस्थे देवस्य तवेतो प्रदवेश्चरार्बाहुभ्यां भोष्टास्ताभ्यां आददेज्ञात्वास्तेन प्राश्रामि बृहस्पतेर्मुखेन या अप्सुन्दर्देवतास्ता इदग्धमयन्तो स्वाहागतं जठरमिन्द्रस्य गच्छ गसिना मे मा संवृद्धा ऊर्ध्वं मे नाभेऽस्सीदा इन्द्रस्य त्वा जठरे दादयामि प्रजापतेर्भागोचोर्यस्वान् वयस्वान् दानापानौ मे पादितमानौ व्यानौ मे पाक्युदानौ व्यानौ मे पाहि ऊर्ध्वस्योज्जमहेदक्षेदरति मामे अच्छेष्ठा अमुत्रामिट्लोकैः च एषा ते अग्रे समित्तया वर्धस्वजाजभ्याजस्व वर्धिषेमहे च भजमाजभ्याजषेमहे एतत्ते देवतपितरयज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञमावतेना यज्ञपातिं तेन मामव मनोज्योतिज्योदामाज्य बृहस्पतिर्यज्ञमिमन्दानोतो अरिष्टं यज्ञगतमिमं ददातु विश्वे देवादयमादयन्तामो प्रतिष्ठा अग्निरोमाजोरुज्येति मनोज्येषं वाजत्यमा पृथवेन प्रोहामि अग्ने सोमोदमपानुततां योऽस्मान् वेट्टयं च भजं दृष्ट्वा वाजस्येनं पृथवेनापोहामि इन्द्राग्न्योरुज्येति मनोज्येषं वाजस्य मा पृथवेन प्रोहामि इन्द्राग्ने तमपानुततां योऽस्मान् वेट्टयं च भजं दृष्ट्वा वाजस्येनं पृथवेनापोहामि वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानाथान् द्यावापृथिवे मित्रावरुणो त्वाविष्ट्यावतां गन्धवजोरिप्तोरिहानामरुतां प्रसादें गच्छ वसावृत्तिर्भूत्वा दिवं गच्छ ततो नो वृष्टिमावाह चक्षुष्पाय चक्षुर्मे पाहि यम्बारजम्बर्जधत्ता अग्ने देवपणभिर्गुह्यमानः तन्ताय तमनजोषं वामेषु न त्वदापते त्वयातै अग्ने प्रियं पातोपीतं सग्गश्रवभागास्तेषा मृगन्तप्रत्तरेष्टा पारदयश्च देवाः इमां वाचामपि विश्वे गणन्त आसद्यात्कन्वर्गेमादयद्वर्गस्वाहावाड गृताते अस्तो दुर्योपादग्गसुम्नेस्तुम्ने मादत्तम् अग्ने दब्जायोदितमपाहिमादित्यो पाहि प्रजत्ते पाहि दुरक्षे पाहि दोरध्मन्यै अभिषन्न प्रतङ्करोणसदायो नौ स्वाहावाद अग्नये वेदपादये स्वाहा सरस्वत्यै यदा भगन्यै स्वाहा कुलोकाले मुदाले यत्तदोर्पादश्लेषदशदयः कपाले उद्वढो विद्वढः सञ्जोहोमि सत्याः सन्तु यजमानस्य कामः स्वाहा आप्यायतां ध्रुवा अभिषा घृतेन यज्ञं यज्ञं प्रतीते वजद्भ्याः सूर्याय ऊदो आदित्या उपस्था वृधा आगा पृथिवी यज्ञे अस्मिन् देवा गातविदो गातमित्वा गातमिद मनादस्पद इमं देव यज्ञस्वाहा पातेधाः संबर्हिरन्दाग अभिषा घृतेन तमादित्यैर्वशोभिः सम्मरुद्भिः समिन्द्र विश्वदेवेभिरन्दान् दिव्यन्नभो गच्छत यत्स्वाहा कस्त्वाभिमुञ्जते सत्त्वाभिमुञ्जते कस्मै अत्त्वाभिमुञ्जते तस्मै अत्त्वाभिमुञ्जते पोषाय रक्षसां भागोऽसि वेषोऽस्ति पवेषोद्वेषतो ग्रीवा उपावे विड्डि वेधा औ अग्ने सुपकधारयेह वृद्धाकर्मण्या अनापाहिनो यथासन् युगोमित्वासुभगसौभागाय पुरोतमं पुरोहोदस्रवस्यन् संवत्सदपजसन्तनोभिरगन्महिमनादसग्गशिवेन
तुष्टासु तत्र विदधातु राजो नो माष्टु तन्वो यज्ज्वलिष्टं यज्ञसञ्जात उपाच शिवे महदन्तट्टत्वा रट्टे महदन्तट्टत्वट्टे महदन्तट्टत्वा दिवविष्णुर्वक्रगतजागते नच्छन्दतो निर्भक्तः योऽस्मान् द्वेष्टयं च वयं दृष्मः अन्तरिक्षे विष्णुर्वक्रगतत्र इष्टोभे नच्छन्दतो निर्भक्तः योऽस्मान् द्वेष्टयं च वयं दृष्मः पृथिव्यां विष्णुर्वक्रगतगायत्रे नच्छन्दतो निर्भक्तः योऽस्मान् द्वेष्टयं च वयं दृष्मः अस्मादन्नादत्ते प्रादिष्ठाय अगन्मत्स्वाह संज्योतिषा भूमा स्वयंभोराजश्रेष्ठोरस्मन्वक्षोदाशिवक्षो मे देहि सूर्यस्यावृतमन्वावर्ते अग्ने गृहपते सुगृहपतिरहं त्वया गृहपत्या भोजासं सुगृहपतिस्त्वं मया गृहपत्या भोजाः अस्तोरिणो गार्गपत्यानतन्तु सतग्गहिमाः चिग्मेनानत्तेजादग्गशेषाद सूर्यस्यावृतमन्वावर्ते पुरविष्णो विक्रामश्चो रक्षया जनस्कृति घृतं घृतयोऽपि पप्रप्रायज्ञपातिं तिर ततो ओजतन्तो नश्च नो मातुनिः अस्मिन् यज्ञत्याङ्गसादकृत्यायामस्मिन्नन्नेऽस्मिन् लोके इदं मे कर्मेदं वीर्यं पुत्रो निसन्तानोतो अग्ने व्रतपते व्रतं चारिष्यामि तच्चाकेजं तन्मे राध्यति इदमहमनृता सत्यमुपैमि कस्त्वा आयुनक्ति सत्त्वा आयुनक्ति कस्मै अत्वायुनक्ति तस्मै अत्वायुनक्ति कर्माणेवां वेषायवाम् इदं मे कर्मेदं वीर्यं पुत्रो न सन्तानोतो अग्ने व्रतपते व्रतं चारिष्यामि तच्चाकेजं तन्मे राधि इदमहमनृता सत्यमुपैमि अग्नये कव्यवाहनाय स्वाहा सोमाय पितृमते स्वाहा अपाहता असुरा रक्षा अग्रे दिशताः ये रूपाणि प्रतिमुञ्चमाना असुराः सन्तः स्वधया चरन्ति परापुरो निपुरो ये भरन्त्यग्निष्टान् लोकाः प्रणोदात्यस्मात् अत्रापितरो मादयुद्धं यथा भागमावृषायुद्धम् अमीमदन्तपितरो यथा भागमावृषायुषत नमो वपितरः सुष्माय नमो वपितरस्तपदे नमो वपितरो यज्जीवं तस्मै नमो वपितरो रसाय नमो वपितरो घोराय मन्यवे स्वधाये वपितरो नमः एतद्दपितरो वासो गृहान्पितरो दत्ता उदायुषा स्वायुषोत्तर्जन्यश्च दामाभिः उदस्थममृता अनो आदत्तपितरो गर्भं कुमारं पुष्कारस्वजं यथेह पुरुषो तत् ऊर्जं वहन्ते रमतं गतं पयक्कीलालं परिश्रुतं स्वधात्तत्पयतमे पितॄन् समिधाग्निन्दो वत्सत गतैर्भोदयता तिथिम् आस्मिन् हव्याजुहोदन उषामिद्धाय शोचसे गतं तीव्रञ्जुहोदन अग्नये जातवेदसे तं ता समिद्भिरङ्गिरो हृदयेन वर्धयामसि भृगच्छोजाजविष्ट्या उपत्वाग्ने हविष्माते घृताचेर्यन्तु हर्यत जुषस्व समिधो मम भूर्भुवः सद्यौरेव भूम्ना भूमिरेव वह्न तस्यास्ते प्रतिपिदेव यजनभिष्टेऽग्निमन्नादमन्नाद्याजादधे आजङ्गौ प्रत्येरक्रमे तथा तन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चारतिरोचनास्य प्राणादापानति व्यक्कन्मखिषो दिवं दृग्गासद्दामपि राजति वाक्पातङ्गायाधीजत प्रतिवस्तोरहद्युपेः अग्निज्योतिषन्त्वा वायुमतीं प्राणपाति स्वर्गाग्रः स्वर्गायोपादधामि भास्वाति अग्निज्योतिज्योतिरग्निस्वाहा सूर्यज्योतिषन्त्वा वायुमतीं प्राणपाति स्वर्गाग्रः स्वर्गायोपादधामि भास्वाति सूर्योज्योतिज्योतिःसूर्यस्वाहा रजोर्देवेनाथमित्रा सजोरात्रेन्द्रावत्या युषानो अग्निर्वेद स्वाहा सजोर्देवेनाथमित्रा सजोरुषथेन्द्रावत्या युषानः सूर्यो वेद स्वाहा इह पुष्ट्यं पुष्टिपतिर्दधात्विह प्रजाग्रामयतो प्रजापातिः अग्नये गृहपातये रजमते पुष्टिपतये स्वाहा
अग्नये अन्नादायान्नापतये स्वाहा अनमित्रं मे अधरकरमित्रमुदग्रधि इन्द्रानमित्रं पश्चान्मेनमित्रं पुरस्कृधि इन्द्रः पश्चादिन्द्रः पुरस्तादिन्द्रो अस्माओ अभिपात विश्वतः इन्द्रो जगाग्गतां मनाग्गतविशोचेनां व्यस्यतात् समिधाच समिद्धो मे अग्नेतिः समेद्धाते अग्नेतिध्यासम् उपप्रयन्तोद्धरं मन्त्रं वोचे माग्नये आरे अस्मेत दृण्वते अग्निर्मोर्धादिभक्ककुप्पति पृथिव्या अयम् अपाङ्गरेताङ्गः जन्मते भावामिन्द्राग्नि आहुवज्जा उपारादादः सहमादयज्जै उपादातारायुषाग्रायीणामुभावाचसातये हुवेवाम् अजन्ते यो निरृत्वयो जतो जातो अरो जथाः तञ्जानन्नग्नारो आधानो वर्धयारयम् अजमिह प्रातमोधाय धातभिर्होता अजष्टो अध्वरेत्स्वीड्याः यमप्रावानो मृगावो विरचर्वणयाणचित्रं विभ्वं विषे अस्य प्रत्रामणद्युदग्ग शुक्रन्दो चक्रे अक्राजः पयः सहस्रधामृषिं तनूपाग्ने च तन्वं मे पाक्यायुर्दा अग्नेस्याजुर्यो मे देहि वर्चोदा अग्ने च वर्चो मे देहि अग्ने जन्मे तन्वा ऊणं तन्मा प्रेण इन्दानात्वा सतग्ग हिमा अद्युमन्तग्ग समे देमहे वयस्वन्तो वयस्कतग्गस्वन्तस्सगस्कृतम् अग्ने तपत्ततं पारमदब्दासो अदाभ्यम् चिद्रावतो स्वस्तिते पारमाधेय समतमग्ने सूर्यश्च वर्चासा कथास्तमृषेणाग्गस्तुतेन सम्प्रियेण धाम्ना समहमाजोषा संवर्चासा सम्प्रजया सग्गराजस्पोषेणाग्निषेय अन्तस्तान्दो वो भक्षेय महस्तमहो वो भक्षेय ऊर्जस्तोर्जं वो भक्षेय राजस्पोषस्तराजस्पोषं वो भक्षेय देवातिरमद्वमस्मिन् योनास्मिन् गोष्ठेऽस्मिन् क्षयेऽस्मिन् लोके इहैवस्तेतो मापागत सग्रहितासे विश्वरोऽप्योज्जामावेशगोपत्तेन उपत्वाग्ने दिवे दिवे दोषावस्तद्धिया भयं नमो वरन्तये मासि राजन्तमध्वराणां गोपामतश्चते देवीं वर्धमानग्रस्वेदमे तनपिदेवासूरवेग्ने सोपायनो भाव रजस्वानस्वस्तये अग्ने त्वन्नो अन्दामुतत्राता शिवो भावावरोत्याः वसोरग्निर्वधुस्रव अच्छा नक्षिध्यमत्तामग्रयन्दाः तं द्वाद्रोजट्टदेदवस्वं नाजानूनमे महसकिभ्यः स नो बोधिश्रुतिहवामनुष्याणो अघायतस्यामस्मात् विलये हि काम्यये हि मयेवक्कामधरानं भोजात् सोमानग्रस्वरानं गृणहि ब्रह्मणस्पदे लक्षीवन्तय्य ओषिजः यो रेवान्यो अहमे महावासि वित्पुष्टिवर्धनः स नास्य शक्तुयस्तुरः मानस्सग्गसो अरारुषो धूक्तिप्रणङ्मर्त्यस्य रक्षानो ब्रह्मणस्पदे महित्रे रामवोस्तुजिक्षं मित्रस्य अर्यं नः दुरादर्शं वरोणस्य न हि तेषा ममाचरणाद्वासुवारणेषु ईशे रिपुरकसग्गसः ते पुत्रासो अदिते प्रदेवसे मध्याय ज्योतिर्यच्छं तदश्रं कदाचनस्तरीराचनेन्द्राचचिदाशुषे पोपेन्नुमागवन् भोजयुन्नुते दानं देवस्य पृच्छते परिते दुर्लभो रथोऽस्मा अश्नोत विश्वताः येन रक्षासि दाशुषाः समिद्धो मासमद्धय प्रजया च धनेन च भूर्भुवस्सस्य प्रजा प्रजया भूजासं सुवीरो वीरैः सुपोषपोषैः नर्यप्रजां मे पाहि सग्गस्य पशून्मे पाहि आगन्न विश्ववेदतमस्त्वम्भ्यं विश्ववित्तामम् अग्ने सम्भ्रालपिद्युम्नमपि स आयच्छस्व अयमग्ने गृहवातिर्गार्गावत्य प्रजावान् वसवित्तामः अग्ने गृहपते विद्युम्नमपि स आयच्छस्व गृहमावेतमावे बद्धमोज्यं बिभ्रातयेमासि ऊर्जं बिभ्रद्दस्वपनाः सुमेधा गृहाणे विमनासा मोदामानः एषा मध्येति प्रवसन्येषो मनसो बहुः गृहाणपक्वयामहे तेनो जानन्तु जानतः उपाहूता यह गाव उपाहूता अजापजाः अतो अन्नत्र कीराल उपाहूतो गृहेषो नः क्षेमाय वशान्ते प्रपद्ये
संयोः प्रघासिनो अवामहे मरुदज्जलदातः करम्भेन सजोषातः यद्ग्रामे अदरण्यसभायां यजेन्द्रिये यदेनश्चक्रमा वयमिदं तदवायजामहे स्वाहा मोषोराजेन्द्राग्रावज्जुदेवैरत्तेष्मादेवदुष्पिण्णभजाः महच्छिद्यस्यामेलुषो यव्याः विष्मातो मरुतो वन्दाते गेः अग्रं कर्म कर्म गतः वाचा वाजो भुवः देवेभ्यः कर्म गत्तास्तं प्रेतदजा भुवः अवाभृतनचं वरनचेरुराजनचं पुनः अवादेवयद्देवकृतमेनो याशिषमवमत्तैर्मद्यागतं पुरुराव्नो देवर्षस्वाहे पूर्णादरविपरापदसुपूर्णा पुनरापत वस्तेव विग्रहेणावाह इषमोज्जग्गदतक्रतो देहि मे ददानि तेन मे देहि मे ते दधौ निहारन्निहारामि निहारन्निहाराज मे स्वाहा अक्षन्न मे मदन्तक्यवप्रियाधोषत अस्तोरदस्सभानवो विप्राणविट्टयामते योजान्विन्द्रते हरे सुचन्द्रशं दावयं मघावन्मन्दषेमहे प्रणोणं पूर्णबन्धुरतुतो याजपसाव अनयोजान्विन्द्रते हरे मनोन् बाहु वामेनाराधग्गरेणत्वमेन पितॄणाञ्जमन्माभिः आनायेतमनः पुनः गद्वेदग्राय जीवते योग्यशौर्यं धृते पुनर्न पितरो मनो ददातु दैव्यो जनाः जीवं राजग्गदेमहि अजग्गसोमं व्रते तव मनस्तोषविप्रातः प्रजावन्तसजेमहि एषते रुद्रभागसहस्रद्राम्भेकजातञ्चोदस्वाहा एषते रुद्रभाग आगस्ते पशुः अवारुद्रमादे मह्यवादेवं त्र्यम्बकं यथा नो वद्यादत्करद्यथा न श्रेयादत्करद्यथा नों जपदाजयात् भेषजमाद भेषजङ्गवे स्वाय पुरुषाय भेषजं सुखं मेषाय मेश्वै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धानम् उर्वारुकमेव बन्धानान् मृत्योर्मुक्षेयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पाति वेदानम् उर्वारुकमेव बन्धानादितो मुक्षेयमामुताः एतेन रुद्रावसेन परो मोजावतो देः अवाततन्वापिना आगावशकृत्ते वासाहिग्गलन्न शिवः शान्तो देः वाजिनां वाजोवत भक्षोऽस्मान् प्रेतः बलाय विश्वे देवाभियत्सम्भवस्तन्माधिनाथ प्रदयाधनेन वाज्यहं वाजेन स्योपाहूत उपाहूतश्च भक्षयामि वाजे वाजे भूयासं सवित्रा प्रचोदादैव्यापावन्तन्तु ते धनुं दीर्घायुष्याय तत्पर्जत्रयायुषं जपदग्रत्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तत्रयायुषं येन दहता प्रकल्पतेरुन्द्रजायुषे वावते तेन देवपामि ब्रह्माणा जीवादवे जीवानाय दीर्घायुत्वाय बलाय प्रजात्वाय ददातो जीवतरदः सदा आयसंभोदं भोदान् चित्तकेतुप्रभानाभान् सम्भान् योरेष्मागस्तेजस्वानादपग्रस्तवन्नभिदवन् रोजरो रोजमानस्य भरत्सोर्भमाय कल्याणः
సొలవక చూచేటి చూపులివి కలువల శేషలు కలికి నీకును సొలవక చూచేటి చూపులివి సొలవక చూచేటి చూపులివి చిలుకుల మొల్లల శేషలు మీలో చిలుకుల మొల్లల శేషలు మీలో నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి కందువ మీనిచ్చ కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి ఆ ఆ తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి మోము మోమురయు ముద్దులివి प्रवर्धनहि प्रतिशतदस्रः संजयस्वाग्ने प्रजाबोधय नम सौभागाय चतुर्मत्तरादिमग्ने विश्वाख्यग्ने दुरितातकस्वतास्मभ्यग्रसकवेरग्रयिन्दाः अनादृश्यो जातवेद अनिष्टतो विरालग्ने क्षत्रवृद्धेदिः विश्वास अपमञ्जन्मानुषेर्भयः शिवाभिरद्यपरे पाहिनो वृदे बृहस्पते सवितर्भोदयेनग्रसग्रसेतं जिच्छन्तराङ्गसग्रशेषाधि वर्धयेनं महते सौभागाय विश्वाय नमनो मदन्तु देवाः अमुद्रभूयादयद्यमस्य बृहस्पते अभिधस्ते रमञ्जः प्रत्योगतामस्विनः मृत्युमस्माद्देवानामग्ने विषजातसेभिः उद्गजं तमादस्मरिः स्वपश्यन्त उत्तरम् देवं देवत्रासूर्यमगन्मज्योतिरुत्तमम् पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अदोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै विद्महे विष्णुभद्राय धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा
ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. కుంభముల కొమ్మకును కుంభరాశి, చెలగు హరి మధ్యకును సింహరాశి. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి, కన్నె పాయపు సతికి కన్నె రాశి. చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి, కన్నె పాయపు సతికి కన్నె రాశి. వన్నెమై పైడి తుల దూగు వనితకు తులారాశి, ఇన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. వృషభరాశి, గామిడి గుట్టు మాటల సతి కర్కాటక రాశి. ఆముకొను నొరపుల మెరయు అతివకు వృషభరాశి, గామిడి గుట్టు మాటల సతి కర్కాటక రాశి. కోమల పూచి గురుమోవి కోమలికి మే
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ नमो